पुरुषं जातमकृतः तेन सेवा अयजन्त साध्यादृतयश्च ये तस्मात् यज्ञात् सर्वभूतः सम्पृतं पृषताज्यम् पशुवृष्टादृचक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः ऋजः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् तस्मात् अजावयः यत्पुरुषं व्यततुको कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु काहुरूपादा उज्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतदस्य यद्वैश्यः पद्यागुंसूत्रो अजायत तस्मात् यज्ञात् सर्वभूतः ऋजः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके जोपयाततः गावो गजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यततुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहो काहुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरोचतस्य यद्वैश्यः पद्यागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एकेजो भयाततः गावो गजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यततुः कथिता विकल्पयन् मुखं किमस्य कौ बाहु काहुरूपादा उज्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः वैश्यः पद्यागुंसूत्रो अजायता